लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं तवैरर्चिन्नर सदा परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्मा परमं यः परायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम् दैवतं देवतानां च भूतानां यो व्ययपिता यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यन्ति पुनरेव युगाक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णुर्नाम सहस्रं मे शृणु पापभयापहम् यानि नामानि गौडानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये ॐ विश्वं विष्णुर्वषट्कारो भूतभाव्या भवत्प्रभो भूतकृद् भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञो क्षर एव च योगो योगविदां नेता प्रधान पुरुषेश्वर नारसिंह वपुः श्रीमानि केशवः पुरुषोत्तमः सर्वशिवस्थाणुर्भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभू शम्भुरादित्या पुष्कराक्षो महास्वना अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो मरप्रभो विश्वकर्मा मनुस्तोष्टा स्थविष्टस्थविरो ध्रुवा आग्राह्य शाश्वतः कृष्णो लोहिताक्ष प्रतर्दना प्रभुतस्त्रीककुबधाम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठश्रेष्ठ प्रजापति हिरण्यगर्भो भूगर्भो माधवो मधुसूदन ईश्वरो विक्रमी धन्वी मेधावी विक्रमाक्रमा अनुत्तमो दुराधर्षः कृतज्ञ कृतिरात्मवाने सुरेशा शरणं शर्मा विश्वरेता प्रजा भव अह संवत् सरो व्यालः प्रत्यय सर्वदर्शनः अजः सर्वेश्वरः सिद्ध सिद्धि सर्वादिरच्युता वृषा कपिरमे आत्मा सर्वयोग विनिश्रिता वसुर्वसुमना सत्या समात्मा संमिता समा अमोघा पुण्डरीकाक्षो वृषकर्मा वृषाकृति रुद्रो बहुशिरा बभ्रुरे विश्वयोनि शुचिस्रवा अमृतः शाश्वतः स्थाणुरे बरारोहो महातपः सर्वगः सर्वविद्भानुरे विश्वक्सेनो जनार्दना वेदो वेदविदं व्यङ्गो वेदाङ्गो वेदवित् कविः लोकाध्यक्षसुराध्यक्षो धर्माध्यक्ष कृताकृतः चतुरात्मा चतुर्व्यूहा चतुर्द्रष्ट चतुर्भुजा भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजा अनघो विजयो जेता विश्वयोनि पुनर्वसु उपेन्द्रो वामनः प्रांशुरमोघ शुचिरुर्जिता अतीन्द्र संग्रह सर्गो धृतात्मा नियमो यमा वेद्यो वैद्य सदा योगी वीरः माधवो मधु अतीन्द्रियो महामायो महोत्साहो महाबल महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युति
अनिर्देश्य वपुः श्रीमान् मे आत्मा महादृदृक् महेश्वासो महीभरिता श्रीनिवास शतां गति अनिरुद्धसुरानन्दो गोविन्दो गोविदाम्पति मरीचिरिदमनोहंसा सुपर्णो भुजगोत्तमः हिरण्यनाभसुतपा पद्मनाभ प्रजापति अमृत्यु सर्वदृक्सिंह सन्दाता सन्धिमान् स्थिरा अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिहा गुरुर्गुरुतमो धामा सत्य सत्य पराक्रमा निमिषो निमिषस्रग्वी वाचस्पतिरुदारधि आग्रणिर्ग्रामणिः श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपादे आवर्तनो निवृत्तात्मा संवृतः संप्रमर्दन अहा संवर्तको बनिरनिलो धरणीधर सुप्रसाद प्रसन्नात्मा विश्वध्रे विश्वभुग विभु सत्कर्ता सत्कृतः साधुर्जन्युर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्ट शिष्टकृत् शुचिः सिद्धार्थ सिद्ध संकल्प सिद्धिद सिद्धि साधन वृषाहि वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानः विविक्त श्रुतिसागर सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसु नैकरूपो बृहद्रूपः शिपिविष्ट प्रकाशनः ओजस्तेजो द्युतिधरः प्रकाशात्मा प्रतापन हृदस्पष्टाक्षरो मन्त्र चन्द्रां सुरभास्कर द्युति अमृतां सुद्भवो भानुः ससबिन्दु सुरेश्वरः औषधं जगतः सेतुः सत्यधर्म पराक्रमा भूतभव्यभवन्नाथ पवनः पावनो नलः कामः कामकृतिकान्ता काम प्रद प्रभु युगादिकृद्युगावर्तो नैकमायो महासनः अदृश्यो व्यक्तरूपः सहस्रजितनन्तजिते इष्टो विशिष्टशिष्टेष्टा शिखण्डी नहुसो वृषः क्रोधः क्रोधकृतिकर्ता विश्वबाहुर्महीधर अच्युत प्रथितः प्राणः प्राणदो वासवानुजः अपां निधिरधिष्ठानमप्रमत्त प्रतिष्ठितः कन्दकन्दधरो धुर्यो वरदो वायुवाहन वासुदेवो बृहद्भानुः रादिदेवः पुरन्दरः अशोकस्तारणस्तारासुरसौरिर्जनेश्वरः अनुकूलसताभरतः पद्मे पद्मनिवेक्षणः पद्मनाभोरविन्दाक्ष पद्मगर्भ शरीरभृदे महर्षिरिद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलः शरभो भीमा शमयज्ञो हविर्हरि सर्वलक्षणलक्षणीयो लक्ष्मीवान् समितिञ्जयः वीक्षरो रोहितो मार्गो हेतुर्दामोदरसः महीधरो महाभागो वेगवानमितासनः उद्भवक्षोभणो देव श्रीगर्भ परमेश्वर करणं कारणं कर्ता विकर्ता गहनो गुहा व्यवसायो व्यवस्थान संस्थान स्थानदो ध्रुवा परर्धि परमस्पष्ट तुष्टपुष्ट सुवेक्षणः रामो विरामो विरजो मार्गो नेयो नयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठ पुरुष प्राणदः प्रणव पृथु
हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतुः सुदर्शनः कालः परमेष्टिपरिग्रहः उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थाणु प्रमाणं बीजमव्ययम् अर्थो महाकोशो महाभोगो महाधन अनिर्भिन्नधविष्टो भूरि धर्मयोपो महामख नक्षत्रनिर्नक्षत्री क्षमा क्षमा समीहना यज्ञयुज्यो महेजश्च क्रतुः सत्रं सतां गति सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रता सुमुखा सूक्ष्मा सुघोषा सुखदा सुहृदे मनोहरो जितक्रोधो वीरबाहुर्विदारणा स्वापना सुवसो व्यापी नैकात्मा नैककर्मकृते वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुप्धर्मकृत् धर्मी सदसाक्षरमक्षरम् अभिज्ञाता सहस्रांशुरिविधाता कृतलक्षणः गवस्तिनेमि सत्त्वस्थः सिंहो भूतमहेश्वरा आदिदेवो महादेवो देवेशो देवभृतिगुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्या पुरातनः शरीराभूतभृतिभोक्ता कपीन्द्रो भूरि दक्षिणः सोमपो मृतपः सोमा पुरुजित् पुरुषोत्तमः विनयो जय सत्यसन्धो दासार्ह सात्वताम्पति जीवो विनयिता साक्षी मुकुन्दो मितविक्रमा आम्बो निधिरनन्तात्मा महोदधिसयुन्तकः अजो महार स्वाभाव्यो जिता मित्रप्रमोदना आनन्दो नन्दनो नन्द सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपति त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गकृतान्तकृते महाबराहो गोविन्द सुसेन कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेदासाङ्गजितः कृष्णो दृढः शङ्करसणोच्युतः वरुणो वारुणो वृक्षा पुष्कराक्षो महामनः भगवान् भगः नन्दी वनमाली हलायुधा आदित्यो ज्योतिरादित्य सहिष्णुर्गतिसत्तमः सुधन्वा खण्डपरशुरी दारुणो द्रविणाप्रदः दिवि स्पृ सर्वदृग्व्यासो वाचस्पतिरयो निजः त्रिशामा सामगः सामा निर्वाणं भेषजं भिषगे संन्यासकृत्समः शान्तो निष्ठा शान्तिपरायणं शुभाङ्गा शान्तिदा स्रष्टा कुमुदा कुबलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ति निवृत्तात्मा संक्षेप्ता क्षेमकृत् शिवः श्रीवत्सवक्षा श्रीवासा श्रीपति श्रीमताम्बरः श्रीधश्रीश श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधरः श्रीकरः श्रेया श्रीमान् लोकत्रयाश्रयः शोक्षसङ्गसतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सद्कीर्तिर्छिन्न संशयः उदीर्ण सर्वतः चक्षुरनीशः शाश्वतः स्थिरः भूषयो भूषणो भूतिर्विशोकशोकनाशना अर्चिस्मानर्चितः कुम्भो विशुद्धात्मा विशोधना अनिरुद्धो प्रतिरथः प्रद्युम्नो मितविक्रमः कालनेमिनिः वीरः सौरिशूरजनेश्वर
त्रिलोकात्मा त्रिलोकेशा केशवः केशिहा हरि कामदेवः कामपालः कामिकान्तकृतागमः अनिर्देशवपुर्विष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद् ब्रह्मा ब्रह्म ब्रह्मा विवर्धन ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रिया महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहवी ताभ्यस्तव प्रियस्तोत्रं स्तुतितो तारणप्रियः पूर्णपूरयिता पुण्यकीर्तिरनामयः मनोजवस्तिरिथकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहवी सद्गतिः सत्कृतिः सत्ता सद्भूति सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवाससुयामुनः भूतावासो वासुदेवः सर्वासु निलयो नलः दर्पः दर्पदो दृप्तो दुर्धरोऽथा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकामूर्तिरव्यक्तः शतमूर्तिशताननः एकोनैकः सवः कः किं यत्तत् पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गचन्दनाङ्गदी वीरः विषमः शून्यो धृताशिरसलसलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकदृगे सुमेधा मेधजो धन्या सत्यमेधाधराधरा तेजो वृषोदुतिधरः सर्वशस्त्रभृताम्बरः प्राग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजा चतुर्मूर्तिः चतुर्बाहुः चतुर्व्यूहः चतुर्गति चतुरात्मा चतुर्भावः चतुर्वेदविदेकपादे समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहा शुभाङ्गो लोकसारङ्गा सुतन्तुस्तन्तुवर्धना इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचना अर्को वाजसनः शृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुराक्षोभ्यः सर्वभागी सुरेश्वरा महारथो महागर्तो महाभूतो महानिधि कुमुदा कुन्दरः कुन्दा परजन्य पावनो नीलः अमृतां सुमृतवपुः सर्वज्ञ सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुजित् शत्रुतापना न्यग्रोधोदुम्बरः स्वत्थः साणुरान्ध्रनिषूदनः सहसासि सप्तजिह्वा सप्तैधा सप्तवाहना अमूर्तिरनघोचिन्त्यो भयकृद्भयनाशना अणुर्बृहति कृशस्थूलो गुणभिन्निर्गुणो महाने अधृता स्वधृता स्वास्य प्राग्वंशो वंशवर्धना भारभृति कथितो योगी योगी स सर्वकामदः आश्रमाश्रमणक्षमा सुपर्णो वायुवाहना धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजित सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्राय प्रियार्होः प्रियकृतप्रीतिवर्धनः विहाय सगतिर्ज्योतिर्सुरुचिर्हुतभुग्विभो रविर्विरोचनः सूर्या सविता रविलोचना
अनन्तो हुतभुग्भोक्ता सुखदो नैकजोग्रजा अनिर्भिन्न सदा मर्षि लोकाधिष्ठानमद्भुतः सनातनः तमः कपिल कपिराप्ययः स्वस्तिदा स्वस्तिकृ स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणा अरौद्रा कुण्डली चक्री विक्रम्युर्जित शासन शब्दातिगः शब्दसः शिशिर सर्वरीकरः आक्रूरः पेशलो दक्षो दक्षिणाक्षमिडाम्बरा विद्वत्तमो वीतभया पुण्यश्रवणकीर्तना उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनपर्यवस्थितः अनन्तरूपो अनन्तश्रीर्जितमन्युर्भयापः चतुरस्रो गभीरात्मा विदिशो व्याधिशो दिशा अनादिर्भुर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमा आधार निलयो धाता पुष्पः स प्रजागरः ऊर्ध्वगः सत्पथासारा प्राणदः प्रणवपण प्रमाणं प्राणनिलया प्राणभृत् प्राणजीवना तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः भूर्भुवस्वस्तरुस्तारा सविता प्रपितामहा यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहना यज्ञभृदि यज्ञकृति यज्ञी यज्ञभुग यज्ञसाधना यज्ञान्तकृति यज्ञगुह्या मन्नमन्नाद एव च आत्मयोनि स्वयं जातो वैखानः सामगायनः देवकी नन्दनः स्रष्टा क्षितिसा पापनाशना शङ्खभृन्नन्दकी चक्री सार्ङ्गधन्वा गदाधरा रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुध ॐ नमः इतीदं कीर्तनीयस्य केशवस्य महात्मना नाम्नां सहस्रं दिव्यानामशेषेण प्रकीर्तितम् यैदं शृणुयान्नित्यं यश्चापि परिकीर्तयेदे नाशुभं प्राप्नुयात् किञ्चित् सोमूत्रेह समानवः वेदान्तगो ब्राह्मणस्य क्षत्रियो विजयी भवेदे वैश्यो धनसमृद्धस्य क्षुद्रसुखमवाप्नुयादे धर्मार्थी प्राप्नुयात् धर्ममर्थार्थी सार्थमाप्नुयात् कामान्वाप्नुयात् कामी प्रजार्थी प्राप्नुयात् प्रजां भक्तिमान्य सदोत्थाय शुचिस्तद्गतमानसा सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेदे यशः प्राप्नोति विपुलं ज्ञातिप्राधान्यमेव च अचलं श्रेयमाप्नोति श्रेयप्राप्नोत्यनुत्तमम् न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगो द्युतिमाने बलरूपगुणान्वितः रोगार्तो मुच्यते रोगाद् बद्धमुच्येत बन्धनात् भयान्मुच्येत भीतस्तु मुच्येतापन्नापदः दुर्गाण्यतितरत्यासु पुरुषः पुरुषोत्तमम् स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम् न वासुदेवभक्तानामाशुभं विद्यते क्वचिदे जन्म मृत्युजरा व्याधि भयं नैवोपजायते इमं स्तवमधीयान श्रद्धाभक्ति सुमन्वितः युज्येतात्मसुखं शान्ति श्रीधृति स्मृतिकीर्तिभिः न क्रोधो न च मात्सर्यं न लोभो न शुभामति
भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे द्यौसचन्द्रार्कनक्षत्राखं दिशो भूर्महोदधी वासुदेवस्य वीर्येण विद्रितानि महात्मनः ससुरासुरगन्धर्वं सयक्षोरगराक्षसं जगद्वशे वर्ततेदं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धि सत्तं तेजो बलं धृति वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञ एव च सर्वागमनमाचार प्रथमं परिकल्पते आचार प्रभवो धर्मो धर्मस्य प्रभुरच्युतः ऋषयः पितरो देवा महाभूतानि धातवः जङ्गमं चेदं जगन्नारायणोद्भवं योगो ज्ञानं तथा साङ्ख्यं विद्याशिल्पादिकर्मसः वेदाशास्त्राणि विज्ञानमेतत् सर्वं जनार्दनात् एको विष्णुर्महद्भूतं पृथग्भूतान्यनेकशः त्रिलोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुगाव्ययः इमं स्तवं भगवतो विष्णुर्व्यासेन कीर्तितं पठेद्यैक्षते पुरुषः श्रेयप्राप्तुं सुखानि च विश्वेश्वरमजं देवं जगतः प्रभवाप्ययं भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवं भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवम् ओम तत्सदिति श्रीमहाभारते शतशास्त्रायां संहितायां वैयासिक्यामानुशासनिके पर्वणि भीष्मयुधिष्ठिरसंवादे श्रीविष्णुर्दिव्यसहस्रनामस्तोत्रं हरि ओम तत्सद् हरि ओम तत्सद् हरि ओम तत्सद्। अथ श्रीमद्भगवद्गीता अथ षष्ठो अध्याय। श्रीभगवानुवाच अनाश्रितः कर्मफलं कार्यं कर्म करोति यः स सन्न्यासी च योगी च न निरग्निर्न चाक्रियः यं सन्न्यासमिति प्राहुर्योगं तं विद्धि पाण्डव न ह्यः सन्न्यस्तसङ्कल्पो योगी भवति कश्चन आरुरुक्षोर्मुनिर्योगं कर्म कारणमुच्यते योगारूढस्य तस्यैव श्रमः कारणमुच्यते यदा हि निन्द्रियार्थेषु न च कर्मस्वनुज्यते न कर्मस्वनुसज्जते सर्वसङ्कल्पसन्न्यासी योगारूढस्तदोच्यते उद्धरेदात्मनात्मानं नात्मानमवसादयते आत्मैव ह्यात्मनो बन्धुरात्मैव रिपुरात्मनः बन्धुरात्मात्मनस्तस्य येनात्मैवात्मना जितः अनात्मना तु शत्रुत्वे वर्तेतात्मैव शत्रुवदे जितात्मना प्रशान्तस्य परमात्मा समाहितः शीतोष्णसुखदुःखेषु तथा मानापमानयोः ज्ञानविज्ञानतृप्तात्मा कुटस्थो विजितेन्द्रियः युक्त इत्युच्यते योगी समलोष्टास्मकाञ्चनः सुरीनिमित्रार्युदासीना मध्यस्थद्वेषबन्धुषु साधुष्वपि स पापेषु समबुद्धिर्विशिष्यते योगी युञ्जीत सततमात्मानं रहसि स्थितः एकाकी अत चित्तात्मा निराशीरपरिग्रह शुचौ देशे प्रतिष्ठाप्य स्थिरमासनमात्मनः नात्युच्छ्रितं नातिनीचं शैलाजिनकुशोत्तरं तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रियः उपविश्यासने युञ्जाद्योगमात्मविशुद्धये समं कायशिरोग्रीवं धारयन्नचलं स्थिरः सम्प्रेक्ष्य नासिकाग्रं दिशश्चानवलोकयने प्रशान्तात्मा विगतिभिरे ब्रह्मचारी व्रते स्थितः मनः संयम्यमच्चित्तो युक्ताशितमत्परः युञ्जन्नेवं सदात्मानं योगी नियतमानसः
शान्तिं निर्वाणपरमां मत्संस्थामधिगच्छति। नात्यस्नतस्तु योगोऽस्ति नैचैकान्तमनस्नतः न चाति स्वप्नशीलस्य जाग्रतो नैव चार्जुन। युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः। यदा विनियतं चित्तमात्मन्येवावतिष्ठते निःस्पृहः सर्वकामेभ्यो युक्त इत्युच्यते तदा। यथा दीपो निवातस्थो नेङ्गते सोपमा स्मृता योगिनो यतचित्तस्य युञ्जतो योगमात्मनः। यत्रो परमते चित्तं निरुद्धं योगसेवया यत्र चैवात्मनात्मानं पश्यन्नात्मनि तुष्यति। सुखमात्यन्तिकं यत्तते बुद्धिग्राह्यमतीन्द्रियं वेत्ति यत्र न चैवायं स्थितः चलति तत्त्वतः। यं लब्ध्वा च परं लाभं मन्यते नाधिकं ततः यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते तं विद्यात् दुःखसंयोगा वियोगं योगसंज्ञितं स निश्चयेन योक्तव्यो योगनिर्विण्णचेतसा। सङ्कल्पप्रभवान् कामान् त्यक्त्वा सर्वान् शेषतः मनसैवेन्द्रियग्रामं विनियम्य समन्ततः शनैरुपरमेदे बुद्ध्या धृतिगृहीतया आत्मसंस्थं मनः कृत्वा न किञ्चिदपि चिन्तयते। यतो यतो निश्चरति मनः चञ्चलमस्थिरं ततस्ततः नियम्यैतदात्मन्येव वशं नयते। प्रशान्तमनसं ह्येनं योगिनं सुखमुत्तमम् उपैति शान्तरजसं ब्रह्मभूतमकल्मषम्। युञ्जन्नेवं सदात्मानं योगी विगतकल्मषः सुखेन ब्रह्मसंस्पर्शमतन्तं सुखमश्नुते। सर्वभूतस्थमात्मानं सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनः। यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति। सर्वभूतस्थितं यो मां भजत्येकत्वमास्थितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते। आत्मौपम्येन सर्वत्र समं पश्यति अर्जुन सुखं वा यदि वा दुःखं स योगी परमो मतः। अर्जुन उवाच योऽयं योगस्त्वया प्रोक्तः साम्येन मधुसूदन यतस्याहं न पश्यामि चञ्चलत्वात् स्थितिं स्थिराम्। चञ्चलं हि मनः कृष्ण प्रमाथि बलवदृढम् तस्याहं निग्रहं मन्ये वायोरिव सुदुष्करम्। श्रीभगवानुवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते। असंयतात्मना योगो दुष्प्राप इति मे मति वश्यात्मना तु यतता शक्यो वाप्तुमुपायतः। अर्जुनोवाच अयति श्रद्धयोपेतो योगाश्चलितमानसः अप्राप्य योगसंसिद्धिं कां गतिं कृष्ण गच्छति। कश्चिन्नो भयविभ्रष्टश्चिन्नभ्रमिव नश्यति अपतृष्टो महाबाहो विमूढो ब्रह्मणः पथि। एतन्मे संशयं कृष्ण छेत्तुमर्हस्य शेषतः तदन्यः संशयस्यास्य चेत्ता न ह्युपपद्यते। श्रीभगवानुवाच पार्थ नैवेह नामुत्र विनाशस्तस्य विद्यते न हि कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति। प्राप्य पुण्यकृतां लोकानुसृत्वा शाश्वती समः शुचीनां श्रीमतां गेहे योगभ्रष्टोऽभिजायते अथवा योगिनामेव कुले भवति धीमताम्।
एतद्धि दुर्लभतरं लोके जन्म यदीदृशम् तत्र तं बुद्धिसंयोगं लभते पौर्वदेहिकम् यतते च ततो भूय संसिद्धौ कुरु नन्दन पूर्वाभ्यासेन तेनैव ह्रियते ह्यवसोऽपि सः जिज्ञासुरपि योगस्य शब्दब्रह्माति वर्तते प्रयत्नाद्यतमानस्तु योगी संशुद्ध किल्बिषः अनेक जन्म संसिद्धस्ततो याति परां गतिम् तपस्विभ्योऽधिको योगी ज्ञानिभ्योऽपि मतोऽधिका कर्मिभ्यश्चाधिको योगी तस्माद्योगी भवार्जुन योगिनामपि सर्वेषां मद्गतेनान्तरात्मना श्रद्धावान् भजते यो मां समे युक्ततमो मतः ओम तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे आत्मसंयमयोगो नाम षष्ठोऽध्याय अथ सप्तमोऽध्याय। श्रीभगवानुवाच मय्यासक्तमनः पार्थ योगं युञ्जन्मदाश्रयः असंशयं समग्रं मां यथा ज्ञास्यसि तच्छृणु ज्ञानं तेऽहं सविज्ञानमिदं वक्ष्याम्यशेषतः यज्ञात्वा नेह भूयोऽन्यजे ज्ञातव्यमवशिष्यते मनुष्याणां सहस्रेषु कश्चिद्यतति सिद्धये यततामपि सिद्धानां कश्चिन् मां वेत्ति तत्त्वतः भूमिरापुनलो वायु खं मनो बुद्धिरेव च अहंकार इति यम्मे भिन्ना प्रकृतिरष्टधा अपरे अमितस्तोन्यां प्रकृतिं विद्धि मे परां जीवभूता महाबाहो ययेदं धार्यते जगते यतद्योनीनि भूतानि सर्वाणीत्युपधारयः अहं कृष्णस्य जगता प्रभवः प्रलयस्तथा मत्तपरतरं नान्यते किञ्चिदस्ति धनञ्जयः मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव रसोऽहमप्सु कौन्तेय प्रवास्मि शशिसूर्ययोः प्रणवः सर्ववेदेषु खं शब्दखे पौरुषं नृषुः पुण्यो गन्धपृथिव्यां च तेजसास्मि विभावशो जीवनं सर्वभूतेषु तपश्चास्मि तव शिशुः बीजं मां सर्वभूतानां विद्धि पार्थ सनातनम् बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहं बलं बलवतां चाहं कामरागविवर्जितं धर्माविरुद्धभूतेषु कामोऽस्मि भरतर्षभः एषैवा सात्विका भावा राजसास्तामसाश्रये मत्त एवेति तान् विद्धि न त्वहं तेषु ते मही त्रिभिर्गुणमयैर्भावैरेभिः सर्वमिदं जगते मोहितं नाभिजानाति मामेभ्यः परमव्ययम् दैवी ह्यसा गुणमयी मम माया दुरत्ययः मामेव ये प्रपद्यन्ते मायामेतान्तरन्ति ते न मां दुष्कृतिनो मूढा प्रपद्यन्ते नराधमाः मया माया परिता ज्ञाना आसुरं भावमाश्रितः चतुर्विधा भजन्ते मां येषु भजन्ते मां जना सुकृतिनोऽर्जुनः आर्तो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभः तेषां ज्ञानी नित्ययुक्ता एकभक्तिर्विशिष्यते प्रियो हि ज्ञानिनोत्यर्थमहं स मे प्रियः उदारः सर्व एवैते ज्ञानी त्वात्मैव मे मतम् आस्थितः स हि युक्तात्मा मामेवानुत्तमां गतिम् बहुनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति स महात्मा सुदुर्लभः कामैस्तैस्तैरितज्ञाना प्रपद्यन्ते न्यदेवतः
तं तं नियममास्ताय प्रकृत्या नियताश्रया यो यो यां तनुं भक्तः श्रद्धयार्चितुमिच्छति तस्य तस्याचलां श्रद्धां तामेव विददाम्यहम् सतया श्रद्धया युक्तस्तस्याराधनमीहते लभते च ततः कामान् मयैव विहितान् हितानि अन्तवत्तु फलं तेषां तद्भवत्यल्पमेधसां देवान् देवयजो यान्ति मद्भक्ता यान्ति मामपि अव्यक्तं व्यक्तिमापन्नं मन्यन्ते मामबुद्धयः परं भावमजानन्तो ममाव्ययमनुत्तमम् नाहं प्रकाश सर्वस्य योगमाया समावृतः मूढोऽहं नाभिजानाति लोको मामजमव्ययम् वेदाहं समतीतानि वर्तमानानि चार्जुनः भविष्याणि च भूतानि मां तु वेद न कश्चनः इच्छादेशसमुत्थेन द्वन्द्वमोहेन भारतः सर्वभूतानि सम्मोहा सर्गे यान्ति परन्तपः येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ता भजन्ते मां दृढव्रताः जरामरणमोक्षाय मामाश्रित्य यतन्ति ये ते ब्रह्म तद्विदुः कृष्णमध्यात्मं कर्म चाखिलम् साधिभूताधिदैवं मां साधियज्ञं स ये विदुः प्रयाणकालेऽपि च मां ते विदुर्यान्ति ते विदुर्युक्तचेतसः प्रयाणकालेऽपि च मां ते विदुर्युक्तचेतसः ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानविज्ञानयोगो नाम सप्तमो अध्याय अथष्टमो अध्याय अर्जुन उवाच किं तद् ब्रह्म किमध्यात्मं किं कर्म पुरुषोत्तमा अधिभूतं च किं प्रोक्तमधिदैवं किमुच्यते अधियज्ञः कथं कोत्र देहेऽस्मिन् मधुसूदन प्रयाणकाले च कथं केयोऽसि नियतात्मभिः श्रीभगवानुवाच अक्षरं ब्रह्म परमं स्वभावोऽध्यात्ममुच्यते भूतभावोद्भवकरो विसर्गकर्मसंजगितः आदिभूतं सरोभाव पुरुषः साधिदैवतम् अधियज्ञोऽहमेवात्र देहे देहभृताम्बरः अन्तकाले च मामेव स्मरन्मुक्त्वा कलेवरम् यः प्रयाति समद्भावं याति नास्त्यत्र संशयः यं यं वापि स्मरन् भावं त्यजन्ते ते कलत्यन्ते कलेवरम् तं तमेव ति कौन्तेय सदा तद्भावभावितः तस्मात् सर्वेषु कालेषु मामनुस्मरयुध्य च मय्यर्पितमनो बुद्धिर्मामेवैष्यस्य संशयम् अभ्यासयोगयुक्तेन चेतसा नान्यगामिना परमं पुरुषं दिव्यं याति पार्थानुचिन्तयन् कविं पुराणामनुशासितार मनोरणीयां समनुस्मरेद्य सर्वस्य धातारमचिन्त्य रूप मादित्यवर्णः तमसा परस्तादे प्रयाणकाले मनसाचलेन भक्त्या युक्तो योगबलेन चैव भ्रुवोर्मध्ये प्राणमावेश्य सम्यक् सतं परं पुरुषमुपैति दिव्यं यदक्षरं वेदविदो वदन्ति विसन्ति यद्यत्तयो वीतरागः यदिच्छन्तो ब्रह्मचर्यं चरन्ति तत्ते पदं संग्रहेण प्रवक्षे सर्वद्वाराणि संयम्य मनोहृदि निरुध्य च मूर्ध्नाधायात्मनः प्राणामास्थितो योगधारणाम् ओमितेकाक्षरं ब्रह्म व्याहरणमामनुस्मरणे य प्रयाति त्यजन् देहं स याति परमां गतिम् अनन्यचेतः सततं यो मां स्मरति नित्यशः तस्याहं सुलभं मन्ये तस्याहं सुलभ पार्थ नित्ययुक्तस्य योगिनः
मामुपेत्य पुनर्जन्म दुःखालयमशाश्वतम् नाप्नुवन्ति महात्मानः संसिद्धिं परमां गतः आब्रह्म भुवनान् लोकः पुनरावर्तिनोऽर्जुनः मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते सहस्रयुगपर्यन्तमहर्यद् ब्रह्मणो विदु रात्रिं युगसहस्रान्तं तेहोरात्रविदो जना अव्यक्ताद्व्यक्तयः सर्वः प्रभवन्त्यः रागमे रात्र्यागमे प्रलीयन्ते तत्रैव व्यक्तसंस्गते भूतग्राम स एवायं भूत्वा भूत्वा प्रलीयते रात्र्यागमेव स पार्थ प्रभवत्यः रागमे परस्तस्मात् भावन्यो व्यक्तो व्यक्तात् सनातनः यः सर्वेषु भूतेषु नश्यत्सु न विनश्यति अव्यक्तोऽक्षर इत्युक्तस्तमाहो परमां गतिं यं प्राप्य न निवर्तन्ते तद्धाम परमं मम पुरुषः स परः पार्थ भक्ता लभ्यस्तुनन्यया यस्यान्तस्थानि भूतानि येन सर्वमिदं ततम् यत्र काले तु नावृत्ति चैव योगिनः प्रयाता यान्ति तं कालं वक्ष्यामि भरतर्षभः आग्निर्ज्योतिरः शुक्लः षण्मासा उत्तरायणं तत्र प्रयाता गच्छन्ति ब्रह्मविदो जना धूमो रात्रिस्तथा कृष्ण षण्मासा दक्षिणायनं तत्र चान्द्रमसं ज्योतिर्योगी प्राप्य निवर्तते शुक्ले कृष्णे गति हेते जगतः शाश्वते मते एकया यात्यनावृत्ति मन्यया वर्तते पुनः नैते श्रुति पार्थ जानन् योगी मुह्यति कश्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुन वीरेषु यज्ञेषु तपस्सु चैव दानेषु यत्पुण्यफलं प्रदिष्टम् अत्येति तत्सर्वमिदं विदित्वा योगी परं स्थानमुपैति साध्यम् ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे अक्षरब्रह्मयोगो नाम अष्टमो अध्याय अथ नवमो अध्याय श्रीभगवानुवाच इदं तु ते गुह्यतमं प्रवक्ष्याम्यनसूयवे ज्ञानं विज्ञानसहितं यद्गत्वा मोक्षसे शुभादे राजविद्या राजगुह्यं पवित्रमिदमुत्तमं प्रत्यक्षावगमं धर्म्यं सुसुखं कर्तुमव्ययम् अश्रद्धधाना पुरुषा धर्मस्यास्य परन्तप अप्राप्य मां निवर्तन्ते मृत्युसंसारवर्त्मनि मया ततमिदं सर्वं जगदव्यक्तमूर्तिना मत्स्थानि सर्वभूतानि न चाहं तेष्वस्थितः न च मत्स्थानि भूतानि पश्य मे योगमैश्वरम् भूतभृन्न च भूतस्थो ममात्मा भूतभावना यथाकाशस्थितो नित्यं वायु सर्वत्र गो महान् तथा सर्वाणि भूतानि मत्स्थानि तुपधारयः सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकां कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहम् प्रकृतिं समवष्टभ्य विसृजामि पुनः पुनः भूतग्राममिमं कृष्णमवसं प्रकृतिर्वसादे न स मां तानि कर्माणि निबध्नन्ति धनञ्जय उदासीनवदासीनमसक्तं तेषु कर्मसु मया दक्षेण प्रकृतिः सूयते सचराचरं हेतुनानेन कौन्तेय जगद्विपरिवर्तते अवजानन्ति मामूढा मानुषीं तनुमाश्रितं परं भावमजानन्तो मम भूतमहेश्वरम् मोघासा मोघकर्माणो मोघज्ञानविचेतसः राक्षसीमासुरीं चैव प्रकृतिं मोहिनीश्रिता महात्मानस्तु मां पार्थ दैवीं प्रकृतिमाश्रितः भजन्त्यनन्यमनसो ज्ञात्वा भूतादिमव्ययम् सततं कीर्तयन्तो मां यतन्तश्च दृढव्रतः नमस्यन्तः स मां भक्ता नित्ययुक्ता उपासते ज्ञानयज्ञेन साप्यन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखम्
अहं क्रतुरहं यज्ञः सोदाहमहमौषधम् मन्त्रोऽहमहमेवाज्यमहमग्निरहं पिताहमस्य जगतो माता धाता पितामह वेद्यं पवित्रमोङ्कार ऋक्षाम यजुरेव च गतिर्भर्ता प्रभो साक्षी निवास शरणं सुहृदे प्रभवः प्रलयस्थानं निधानं बीजमव्ययम् तपाम्यहमहं वर्षं निगृह्णामि सृजामि च अमृतं शैवमृत्युश्च सदसत्साहमर्जुनः त्रैवेद्यमां सोमपः पूतपापा यज्ञैरिष्ट्वा सुरगतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकमश्नन्ति दिव्यान् दिवि देवभोगान् ते तं भुक्ता स्वर्गलोकं विशालं क्षीणे पुण्ये मर्त्यलोकं विशन्ति एवं त्रयीधर्ममनो प्रपन्ना गतागतं कामकामा लभन्ते अनन्या चिन्तयन्तो मामे जना पर्युपासते तेषां नित्यभियुक्तानां योगक्षेमं वहाम्यहम् यपन्ये देवता भक्ता यजन्ते श्रद्धयान्विता तेऽपि मामेव कौन्तेय यजन्त्य विधिपूर्वकम् अहं हि सर्वयज्ञानां भोक्ता च प्रभुरेव च न तु मामभिजानन्ति तत्त्वेन तस्य वन्ति ते यान्ति देवव्रता देवान् पितॄन्यान्ति प्रीतिव्रता भूतानि यान्ति भूतेज्या यान्ति मद्याजिनेऽपि मां पत्रं पुष्पं फलं तोयं यमे भक्त्या प्रयच्छति तदहं भक्तिपरितमस्नामि प्रयतात्मनः यत्करोषि यदश्नासि यज्जुहोषि ददासि यत्तपस्यसि कौन्तेय तत्कुरुष्व मदर्पणम् शुभाशुभफलैरेवं मोक्षसे कर्मबन्धने संन्यासयोगयुक्तात्मा विमुक्तो मामुपैष्यसि समोऽहं सर्वभूतेषु न मे देशेऽस्ति न प्रियः ये भजन्ति तु मां भक्त्या मयि तेषु चाप्यहम् अपि चेत्सु दुराचारो भजति मामनन्यभागे साधुरेव समन्तव्य सम्यग् व्यवसितो हि सः क्षिप्रं भवति धर्मात्मा शाश्वतशान्तिं निगच्छति कौन्तेय प्रतिजानीहि न मे भक्त प्रणश्यति मां हि पार्थ व्यपाश्रिता योऽपि स्युपापयोनयः स्त्रियो वैश्यस्तथा शूद्रास्तेऽपि यान्ति परां गतिम् किं पुनर्ब्राह्मणा पुण्या भक्त्या राजर्षयस्तथा अनित्यमसुखं लोकमिमं प्राप्य भजस्व मां मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामे वैश्यस्य युक्तैव मात्मानं मत्परायणः ओम तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे राजविद्या राजगुह्ययोगो नाम नवमो अध्याय अथ दशमो अध्याय श्रीभगवान् उवाच भूय एव महाबाहो शृणु मे परमं वच यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितकाम्यया न मे विदुषुरगणः प्रभवं न महर्षय अहमादिर्हि देवानां महर्षीणां स सर्वशः यो मामजमनादिं च व्यक्ति लोकमहेश्वरम् असम्मूढसमरतेषु सर्वपापैः प्रमोच्यते बुद्धिर्ज्ञानमसम्मोह क्षमा सत्यं दमः शमः सुखं दुःखं भवो भावो भयं च भयमेव च अहिंसा समता तुष्टिस्तपोदानं यशो यशः भवन्ति भावभूतानां मत्त एव पृथग्विधः महर्षय सप्त पूर्वे चत्वारो मनवस्तथा मद्भावमानसा जाता येषां लोकैः प्रजा एतां विभूतिं योगं च मम यो वेत्ति तत्त्वतः स्वविकम्पेन योगेन युज्यते नात्र संशयः अहं सर्वस्य प्रभवो मत्त सर्वं प्रवर्तते इति मत्ता भजन्ते मां बुधा भावसमन्वितः मच्चित्ता मद्गतप्राणा बोधयन्त परस्परं कथयन्त स मां नित्यं तुष्यन्ति च रमन्ति च तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं
ददामि बुद्धियोगं तं येन मामुपयान्ति ते। तेषामेवानुकम्पार्थमहमज्ञानजं तमः नाशयाम्यात्मभावस्तो ज्ञानदीपेन भास्वतः। अर्जुनोवाच परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यमादिदेवमजं विभुम्। आहुस्त्वां ऋषयः सर्वे देवर्षि नारदस्तथा आशितो देवलो व्यासः स्वयं चैव ब्रवीषि मे। सर्वमेतद्धृतं मन्ये यन्मां वदसि केशवः न हि ते भगवन् व्यक्तिं विदुर्देवान् दानवः। सोऽयमेवात्मनात्मानं व्यत्थतं पुरुषोत्तम भूतभावन भूतेश देवदेव जगत्पते। वक्तुमर्हस्य शेषेण दिव्यह्यात्मा विभूतयः याभिर्विभूतिभिर्लोकानि मास्तां व्याप्य तिष्ठसि। कथं विद्यामहं योगिं त्वां सदा परिचिन्तयन् केषु केषु च भावेषु चिन्त्योऽसि भगवन्मया। विस्तरेणात्मनो योगं विभूतिं च जनार्दन भूय कथय तृप्तिर्हि शृण्वतो नास्ति मे मृतं। श्रीभगवानुवाच हन्त ते कथयिष्यामि दिव्याह्यात्मविभूतय प्राधान्यत कुरु श्रेष्ठ नास्त्यन्तो विस्तरस्य मे। अहमात्मा गुणाकेश सर्वभूताशय स्थितः अहमादिश्च मध्यं च भूतानामन्त एव च। आदित्यानामहं विष्णुर्ज्योतिषां रविरं सुमान् मरीचिर्मरुतामस्मि नक्षत्राणामहं शशि। वेदानां सामवेदोऽस्मि देवानामस्मि वासव इन्द्रियाणां मनसास्मि भूतानामस्मि चेतना। रुद्राणां शङ्करस्सास्मि वित्तेषो यक्षरक्षसां वसूनां पावकस्सास्मि मेरुशिखरिणामहम्। पुरोदशां समुख्यं मां विद्धि पार्थ बृहस्पतिं सेनानीनामहं स्कन्दसरसामस्मि सागर। महर्षिणां भृगुरहं गिरामस्मेकमक्षरम् यज्ञानां जपयज्ञोऽस्मि स्थावराणां हिमालय। अश्वत्थ सर्ववृक्षाणां देवर्षीणां च नारद गन्धर्वाणां चित्ररथ सिद्धानां कपिलो मुनि। उच्चैस्रवसमस्वानां विद्धिं माममृतोद्भवम् ऐरावतं गजेन्द्राणां नराणां च नराधिपम्। आयुधानामहं वज्रं धेनूनामस्मि कामधुगे प्रजनस्सास्मि कन्दर्प सर्पाणामस्मि वासुकी। अनन्तस्सास्मि नागानां वरुणो यदसामहं पितॄणामर्यमासास्मि यमः संयमतामहं। प्रह्लादस्सास्मि दैत्यानां कालकलयतामहं मृगाणां च मृगेन्द्रोऽहं वैनतेयस्य पक्षिणां। पवनः पवतामस्मि रामशस्त्रभृतामहं जषाणां मकरस्सास्मि स्रोतसामस्मि जाह्नवी। सर्गाणामादिरन्तश्च मध्यं चैवाहमर्जुन अध्यात्मविद्यानां बाधप्रवदतामहम्। अक्षराणां मकारोऽस्मि द्वन्द्वसामासिकस्य च अहमेवाक्षयः कालो धाताहं विश्वतोमुखः। मृत्युः सर्वहरस्साहमुद्भवस्य भविष्यताम् कीर्तिशिर्वाक्च नारीणां स्मृतिर्मेधा धृतिः क्षमा। बृहत्साम तथा साम्नां गायत्री छन्दसामहं श्मासानां मार्गशीर्षोऽह मृतूनां कुसुमाकर। दूतं छलयतामस्मि तेजस्तेजस्विनामहं जयोऽस्मि व्यवसायोऽस्मि सत्त्वं सत्त्ववतामहं। वृष्णीनां वासुदेवोऽस्मि पाण्डवानां धनञ्जय मुनीनामप्यहं व्यासः कवीनामसुना कवि। दण्डो दमयतामस्मि नीतिरस्मि जिगीषतां मौनं चैवास्मि गुह्यानां ज्ञानं ज्ञानवतामहं। यच्चापि सर्वभूतानां बीजं तदहमर्जुन न तदस्ति विना यत्स्यान्मया भूतं चराचरम्। नास्तो नान्तोऽस्ति मम दिव्यानां विभूतीनां परन्तप एषदुद्देशतः प्रोक्तो विभूतिर्विस्तरो मया। यतद्विभूतिमत्सत्त्वं श्रीमर्दुर्जितमेव वा तत्तदेवावगत्सत्त्वं मम तेजोससम्भवम्। अथवा बहुनैतेन किं ज्ञातेन तवार्जुन
विष्टम्यहमिदं कृत्स्नमेकांशेन थितो जगते मेकांशेन थितो जगत्। ॐ तत्सदिति श्रीमद्भगवद्गीतासुपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विभूतियोगो नाम 10मो अध्याय। हरि ओम तत्सत्, हरि ओम तत्सत्, हरि ओम तत्सत्। हरे कृष्ण। ओम हर हर महादेव शम्भो। हजुरहरू सबैले मेरो यो गार्गी चौलागा युट्युब च्यानलबाट जतिले लाइभ हेर्नुभयो हजुरहरू सबैले सुनेर पुण्य लाभ लिनुभयो होला र हजुरहरू जसले हेर्नु भएको छ सब्स्क्राइब गर्न पनि नभुल्नुहोला। मेरो यो गार्गी चौला युट्युब च्यानलबाट विभिन्न प्रकारका कथा सत्सङ्ग पाठमा लिएर हरेक दिन उपस्थित हुनेछु। महाभारतको कथा हुनेछ भोलि र भोलि दिव्य आरती पनि भगवान शङ्करको हुन्छ। हजुरहरूले मेरो महाभारतको सभा पर्वको कथा आदि पर्वको अन्तिम कथा पाठ लिएर म उपस्थित हुनेछु। हजुरहरू सबैले सुनेर लाभ लिनुहोला। सबैको दिन शुभ रहोस्, मङ्गल होस्। शुभरात्रि। हर हर महादेव।